राधे कृष्णा। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 67 रासक्रीडे 3 भगवतस्तिरोधानं पुनः प्रादुर्भावश्च ट्यून् मोक्ष स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापूर्मदमम्बुजाक्ष्यः निलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभितां तावत् जातगर्वाम् अधिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विधूरम् तया सह स्वैरविहारकारी तिरोहिते त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् हा चूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर इत्यादितास्त्वत्प्रवना विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुना तडान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया वियुक्तां तदृशुश्च राधां ततः समं ता विपिने समन्तात् तमोवधारावति मार्गयन्त्यः पुनर्विमिश्रा यमुना तडान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोगणमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनम् आत्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुः प्रमदादिभारात् स त्वं गतात् पालय मारुतेश। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।